ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ಇವತ್ತು ನಾವು ಕೇಳುವ ಮಂತ್ರ ಪ್ರತಿಯೊಬ್ಬರಿಗೂ ಪ್ರತಿದಿನ ಸಹಾಯ ಮಾಡ್ತದೆ. ಈಗಿನ ಕಾಲದಲ್ಲಿ ಪ್ರತಿಯೊಬ್ಬರು ಪ್ರತಿದಿನ ಯಾವುದಾದರೂ ಒಂದು ವಾಹನದಲ್ಲಿ ಪ್ರಯಾಣ ಮಾಡ್ತೇವೆ. ಹಾಗಾಗಿ ಪ್ರತಿಯೊಬ್ಬರು ಈ ಮಂತ್ರವನ್ನು ಕೇಳಿ. ಈ ಮಂತ್ರದ ಹೆಸರು ಸುಖ ಪ್ರಯಾಣ ಮಂತ್ರ. ಈ ಮಂತ್ರ ಅಪಘಾತಗಳನ್ನು ತಪ್ಪಿಸ್ತದೆ ಮತ್ತು ನಮಗೆ ಪ್ರಯಾಣ ಮಾಡುವಾಗ ರಕ್ಷಣೆಯನ್ನು ಕೊಡ್ತದೆ. ಮನೆಯಿಂದ ಹೊರಗೆ ಹೋಗುವಾಗ ಈ ಮಂತ್ರವನ್ನು 21 ಬಾರಿ ಪ್ರತಿದಿನ ಕೇಳಿ. ಸಾಧ್ಯವಾದರೆ ಮಂತ್ರವನ್ನು ಬೈಹಾರ್ಟ್ ಮಾಡಿ ಹಾಗೂ ತುಂಬ ಜನರಿಗೆ ಈ ಮಂತ್ರವನ್ನು ಹೇಳಿಕೊಡಿ, ಅಥವಾ ಈ ವಿಡಿಯೋವನ್ನು ಶೇರ್ ಮಾಡಿ, ಅಥವಾ ವಿಡಿಯೋಗೆ ಲೈಕ್ ಹಾಗೂ ಕಮೆಂಟ್ ಮಾಡಿ. ಈ ರೀತಿ ಕೂಡ ತುಂಬ ಜನರಿಗೆ ವಿಡಿಯೋ ತಲುಪ್ತದೆ ಮತ್ತು ಅವರಿಗೂ ಕೂಡ ಸಹಾಯ ಮಾಡಿದ ಹಾಗೆ ಆಗ್ತದೆ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ, ಮಹಾವಿಷ್ಣು ದೇವರು ಯಾವ ಸಾಗರದಲ್ಲಿ ವಾಸಿಸುತ್ತಾರೆ ಅಂತ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಡಿ, ಕ್ಷೀರಸಾಗರ. ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಹನುಮಂತಪ್ಪ ಕೆ ಜಾದರ್. ಹನುಮಂತಪ್ಪ ಅವರೇ ಪ್ರತಿದಿನ ಈ ಮಂತ್ರವನ್ನು ಕೇಳಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ಗರುಡ ದೇವರ ತಾಯಿಯ ಹೆಸರೇನು? A, Anasuyadevi, B, Kritikadevi, C, Vinatadevi, D, Savitri Devi. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ ಈಗ ಭಕ್ತಿಯಿಂದ ಈ ಸುಖ ಪ್ರಯಾಣ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ಶ್ರೀ ಗರುಡಾಯ ನಮಃ ಅಂತ ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನೋ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ಕುಂಕುಮಾಂಕಿತವರ್ಣಾಯ ಕುಂದೇಂದುಧವಲಾಯ ಚ ವಿಷ್ಣುವಾಹನ ನಮಸ್ತುಭ್ಯಂ ಪಕ್ಷಿರಾಜಾಯ ತೇ ನಮಃ. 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 ಕುಂಕುಮಾಂಕಿತವರ್ಣಾಯ ಕುಂದೇಂದುಧವಲಾಯ ಚ। विष्णुवाहन नमस्तुभ्यं पक्षिराजाय ते नमः। कुङ्कुमाङ्कितवर्णाय कुन्देन्दुधवलाय च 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 विष्णुवाहन नमस्तुभ्यं पक्षिराजाय ते नमः। ಧನ್ಯವಾದಗಳು.